नमस्कारः मित्राणि, अद्य वयम् एकं सुभाषितं तस्य अर्थं च ज्ञास्यामः। यस्यास्ति वित्तं स नरः कुलीनः, स पण्डितः स श्रुतवान् गुणज्ञः, स एव वक्ता स च दर्शनीयः, सर्वे गुणाः काञ्चनमाश्रयन्ति। यस्यास्ति वित्तं स नरः कुलीनः, यस्य वित्तमस्ति, यस्य धनमस्ति, सः पुरुषः नरः कुलीनः, सत्कुलप्रसूतः, स पण्डितः स श्रुतवान् गुणज्ञः, सः एव विद्वान्, सः एव प्राज्ञः गुणसम्पन्नः, स एव वक्ता स च दर्शनीयः, सः एव वाक्यविशारदः सुन्दरः च। सर्वे गुणाः काञ्चनमाश्रयन्ति, एते सर्वे गुणाः काञ्चनमाश्रयन्ति, वित्तमाश्रयन्ति, धनमनुसृत्य भवन्ति इति अर्थः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।